Hey, Vishnu and devotees, thank you for joining today. We wanted to read the Katha of Pasankusa Ekadasi. The glories of Pasankusa Ekadasi, which occur during the waxing moon in the month of September-October, are described in Brahma Vaivarta Puran in the conversation between Lord Krishna and Maharaj Yudhishthir. Maharaj Yudhishthir said, "Oh Madhusudan, what is the name of the Ekadasi that occurs during the waxing moon in the month of September-October? Please be kind and explain this to me." Lord Krishna replied, "Oh, best of kings, the name of this Ekadasi is Pasankusa Ekadasi. Now, please hear the glories of this Ekadasi that destroys all one's sins. Some people also call this Ekadasi Pasankusa Ekadasi. One should particularly worship Lord Padmanabh on the day of this Ekadasi. This Ekadasi awards a person heavenly pleasures, liberation, and his desired results. Just by chanting the holy names of Lord Vishnu, one can attain the piety of visiting all the holy places on the earth. If a conditioned soul, in spite of indulging in various sinful activities due to illusion, takes shelter and offers obeisances at the lotus feet of Lord Hari, who is expert in delivering the fallen souls, then such a person does not have to go to hell. Those Vaishnavas who criticize Lord Shiva and those Shivites who criticize Lord Vishnu will both undoubtedly go to hell. The result one obtains by performing 1,000 horse sacrifices or by performing 100 Rajasuya sacrifices cannot be equal to the 1/6 portion of the piety one obtains by following this Ekadasi. There is no piety in this world which is equal to the piety earned by observing this Ekadasi. A very powerful Ekadasi. Therefore, there is no other day as sanctified as this day of Ekadasi, which is very dear to Lord Padmanabh. O King, as soon as a person fails to observe Ekadasis, sins begin to reside in his body. This Ekadasi awards its followers heavenly pleasures, liberation, freedom from disease, beautiful women, wealth, and food grains. Of course, we don't desire any of that. We simply want to become servants of the Lord. O maintainer of the earth, if one observes this Ekadasi and remains awake on this night, he easily goes to the abode of Lord Vishnu. Lord Krishna continued, O best of kings, by observing the vow of this Ekadasi, one can deliver 10 generations from his mother's family, 10 generations from his father's family, and 10 generations from his wife's family. So it's interesting, this Ekadasi falls just after Shraddha, the first Ekadasi after Shraddha. If a person observes this Ekadasi either in his childhood, youth, or old age, he does not suffer the miseries of material existence. One who strictly observes this Pasankusa or Pasankusa or Pasankusa Ekadasi is relieved of all sinful reactions, and at the end of life, he returns to the abode of Lord Vishnu. If a person gives away gold, sesame seeds, land, cows, food grains, water, umbrellas, or shoes in charity, then such a person does not have to go to the abode of Yamraj. Anyone who spends this day without engaging in pious activities like a dead man, although he's breathing. His breathing is compared to the bellows of the blacksmith. O best of kings, a person who digs wells and lakes for the benefit of others, who donates land and houses, and who performs other pious activities such as sacrifices, is not subjected to the punishment of Yamraj. It is a result of piety only that people live long lives, become rich, take birth in high-class families, and become free from disease. The purport is that the direct result of observing Ekadasi is to attain devotional service to Krishna. An indirect result is to attain temporary material benefits. Very dangerous, these temporary material benefits, because when we become comfortable in this world, we become a little bit lax.
in terms of spiritual effort, because we're so comfortable. We begin to enjoy this world, and enjoying this world, unfortunately, is pretty much mutually exclusive from attaining the spiritual world. If one enjoys in this world, then it is highly unlikely one will attain the spiritual world, because this world is shashvatam dukhalayam, is temporary and it's full of unhappiness. But if we get some happiness in this world, it will very easily divert us from our spiritual goals. So material benefits can be seen as a curse, because they will stop us probably from making spiritual progress, unless one is very strong and fixed in his determination. No matter how much wealth or followers or whatever one has, one sticks to one's spiritual sadhana practice. That's really good, but it's very difficult, as we all will have experienced, that once we get a little comfort, then we tend to shy away or do less spiritual work, thinking that, hey, I am the cause of my happiness and I don't need anybody else. Anyway, that's my 2-penny bit. Anything you'd like to share, Lena or Radhika? Okay, in that case, if Radhika would like to share the Vishnu Sahasranam. Yes, Prabhu. Hare Krishna. Could you allow me to share my screen, please? Oh, yes, of course. Forgot to do that. 1 second. Thank you. Oops, 1 second. Okay, you should be able to do it now. Great. Fantastic. So, Sahasranam is extremely powerful, because we're simply chanting the names of the Lord, the names, and especially on Ekadasi. It's very auspicious. So thank you very much, Prabhu. Let us start. Oh, thank you. Namaum Vishnu Padha. Oh, sorry. Let me start with the Namaum Vishnu Padhaya Krishna Prishthaya Bhutale Srimate Bhakti Vedanta Swaminiti Namini Namaste Saraswati Deve Gauravani Pracharini Nirvishesha Shunyavadi Paschat Deshatarine Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shri Vasadi Gaur Bhaktavrinda Hare Krishna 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 Hare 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 Ram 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 Hare Hare. All right. I shall chant the Vishnu Sahasranam now. Hare Krishna. Om Shuklam Bharadaram Vishnum Shashivarnam Chaturbhujam Prasannavadanam Dhyayet Sarva Viknopashantaye Vyasam Vasishthanaptaram Shakteh Portamakalmasham Parasharatmajam Vande Shukatatam Taponidhim Vyasaya Vishnu Rupaya Vyasa Rupaya Vishnave Namo Vai Brahmanidhaye Vasishthaya Namo Namaha Avikaraya Shuddhaya Nityaya Paramatmane सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैश्वम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि सशर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कं कमर्चन्तः प्राप्नुयोर्माणवाशुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं च पन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मरोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः
तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेरच्चैन्नरः सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यःपरायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानां यो यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं ने शृणु पापभयापहम् यानि नामानि गुम्नामि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विशर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुस्तुप्तथा देवो भगवान् देवकीसुतः अमृतांशुत्ववो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठुप् छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दन षष्ठेति शक्तिः उद्भवः क्षोभनो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीलकम् शाङ्गधन्वागधाधरयत्रस्तं रथाङ्गपाणिरक्षोभयति नेत्रम् त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनः कालयति दिग्बन्धः श्रीविश्वरूपयति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणिविलसत्सैकते मुक्तिकानां मालाक्लृप्तासनस्थस्फटिकमणिनिभैर्मुक्तिकैर्मण्डिताङ्गः शुभ्रैरप्रैरतभ्रैः उपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीन पुनीयाधरिनलिलगधा शङ्खपाणिर्मुकुन्दः बुःपादौ यस्य नाभिर्वियतसुरनिलश्चन्द्रसूर्योच्चनेत्रे कर्णावासा शिरोध्यो मुखमपि दहनो यस्य वास्तेयमोक्तिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रं यतेतं त्रिभुवनवपुषं विष्णुमुंशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं शकिरीतकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलस्थोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुधस्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाख्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णुर्वषत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो शैर्येव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूताधिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवप्रभुरीश्वरः स्वयं शम्भुरादित्य पुष्कराक्षो महास्वनः अनाधिनिधनो धाता विधातातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्तविरो ध्रुवः अग्राय शाश्वतकृष्णो लोहिताक्षप्रदत्तनः
प्रभूतस्तिककुद्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजापवः अह संवत्सरोऽप्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धिः सर्वाद्युरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमनः सत्यः समात्मा संविदः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्धंशश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाजितः अनघो विजयोजेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघः सुचिरूजितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभ प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मशनः शास्ता विशुरात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्भि वाचस्पतिरुरारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संभ्रमर्धनः अह संवर्तको वह्निनलिनोधरणीधरः सुप्रसादप्रसन्नात्मा विश्वदित् विश्वभुक् विभुः सत्कर्ता सत्कुतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छिचिः सिद्धार्थसिद्धसङ्कल्प सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्तनो वर्तमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजोद्युतिरः प्रकाशात्मा प्रतापनः बुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृतांशुद्भवो भानुः सुरेश्वरः औषधं जगजस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृत्युदावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्ठेष्ठ शिखण्डी नरुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतितप्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्र प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारनस्तारः शूरः शौरिजनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिपेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृत् महद्धृतो वृत्तात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परदि परमस्पष्टः सुष्ठः पुष्टः सुपेक्षणः रामो विरजो मार्गो नेयो नयोनियः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषप्राणदप्रणवपृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुर्सुदर्शनकालपरमेष्ठिपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावनस्थानुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमि नक्षत्री क्षामः क्षामः समीहनः यज्ञयुज्यो महीज्यष्टु क्रतुः सत्रं सताङ्गतिः
सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखसूक्ष्मः सुघोषः सुगतः सुहृद् मनोहरोजितक्रोधो वीरभाभुर्विधारणः स्वापनस्ववशो व्यापी नैकात्मा अनैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भोधनेश्वरः धर्मभृद्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः कबस्तिनेमिर्सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृत्पोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो धाशारः सात्वतां पतिः जीवो विनयता साक्षी मुकुन्दोमितविक्रमः अम्बोनिधिरदन्तात्मा महोधतिशयोऽन्तकः अजो महार्ह स्वाधाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षिर्कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्थितसाध्यक्ष महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितकृष्णो धृतः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुद्धारुणो द्रविणप्रदः दिवस्पृक्सर्वदिव्यासो वाचस्पतिरयो निजः त्रिसामासामगस्साम निर्वाणं भेषजं सन्न्यासकृश्च निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदश्रेष्ठा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तीति वृत्तात्मा संसेक्षाक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमदाम्बरः श्रीधर श्रीश श्रीनिवास श्रीनिधिल श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतिश्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोदनः अनिरुद्धो प्रदितरप्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपालः कामी कान्तकृतागमः अनिर्देश्यवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोत्रारणप्रियः पूर्णपूर्णयदा पुण्यपुण्यकीर्तिरनामयः मनोजवस्थितधरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कुति सत्ता सम्भूति सत्तरायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दुप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एकोनैकस्य वक्कं किं यत् यत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो कृताशीरजलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोककृत् सुमेधा मेधजोदन्यः सत्यमेधाधराधरः तेजो वृषोदितिरः सर्वषष्ठभुताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गताकृचः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गुलोकसारङ्गस्तुतन्तुस्तन्तुवर्तनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दररत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभः सर्वभागीश्वरेश्वरः महाहृतो महाकर्तो महाभूतो महानिधिः कुमुदकुण्डरकुण्डप्रजन्नः पावनो निलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यक्रोधोदुम्बरो स्वास्तच्चानूरान्दनिषूदनः सहस्राक्षी सप्तजिह्वः सप्तैधा सप्तवाहनः
अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अनुबृहत्तु शस्तुलो गुणवन्नुगुणो महान् अदृदस्वदृदस्वास्तक् प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमशमनः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसमो नियन्ता नियमो यमः सत्त्ववान् सात्विका सत्य सत्यधर्मपरायणः अभिप्रायप्रियाहूर्ह प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचित्तभुविक् विभुः रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तहुत भुक्पोक्ता सुखदोनैकदोग्रजः अनिर्भिन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदस्वस्तिकुत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोधकुण्डली चक्री विक्रम योजितशासनः शब्दादिकशब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयपुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्योर्भयापहः चतुरश्लोकभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वगः सप्तताचार प्राणदप्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरार्तिकः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञप्रत्यज्ञकृत्यज्ञ यज्ञप्रत्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिस्वयं जातो वैखानः सामगायनः हे गूगल स्टॉप वैखानः सामगायनः देवकीनन्दनः श्रेष्ठः शिटीशपापनाशनः शङ्खभृन्नन्दकी चक्री श्राङ्गदन्वागधाधरः रथाङ्गपाणिरक्ष्योपि सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमालिकदीशाङ्की शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालिकदीशाङ्की शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालिकदीशाङ्की शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशिक्षेण प्रकीर्तितम् यैदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमुद्रस्य शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजाति चाप्नुयात् प्रजां भक्तिमान्यः सतोताय स्तुतिस्तत्कथमानसः सहस्रं वासुदेवस्य नाम्नामेकत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः नोत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येत आपन्न आपदः दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः युज्येतात्मसुखं शान्ति श्रीदतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे ध्यौसजन्धार्कनक्षत्रखं दिशो भूर्महोदतिः वासुदेवस्य वीर्येण वृदतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्तते तं कृष्णः सचराचरम् इन्द्रियाणि मनोबुद्धिर्सत्त्वं तेजो बलं द्युतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमं परिकल्पते आचारप्रभुवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि दातवः जङ्गमां जङ्गमं चेदं जगन्नारायणोद्भवम्
Yogo Jnanam Thatha Sankyam Vidya Shilpadi Karma cha Vedashashthani Vijnane Etat Sarvam Janardhanat Eko Vishnur Mahatbhutam Prutak Bhutananekvashah Trilokan Vyapa Bhuktatma Bhukte Vishwabhuva Vyayah Imam Stavam Bhagavator Vishnor Vyasena Kirtitam Patetyaichet Purusha Shreya Praptum Sukhani cha Vishweshwaramajam Devam Jagataprabhuma भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् श्रीनते यान्ति पराभवम् ॐ नम इति श्री अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्रात्रा भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयो ॐ नम इति श्रीव्यास उवाच वासनाद् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ते ॐ नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डिते नित्यं श्रोतुमिच्छाम्यहं प्रभो श्री ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नम इति ब्रह्मोवाच नमोऽस्त्वन्ताय सहस्रमूर्तये सहस्रपादाक्ष शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिणे नमो ॐ नम इति श्रीसञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूते ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्था विषण्णास्तितिलाश्च भीता घोरेषु च व्याश्च वर्तमानाः संकीर्त्य नारायण शब्दमार्तं विमुक्तदुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु ॐ तत्सत् हरे कृष्ण Wonderful, Radhika. Thank you so much. Amazing, as always. Do you have time to do anything more? Shall we do just one verse? Yes. Because Yes. just one verse, Yes. and then I'll jump out of the meeting. Yes. Yes, absolutely. Because I find it so hard to say no, and the more we read, the better. No, that's good. That's good. Thank you. Just the first verse, maybe, because it's Yes. so popular and everybody would be familiar with this verse. Yes, very good. The first thing that many people chant when at the start of a prayer, maybe. Right. It's a meditation on Mahavishnu. Hmm. That's the verse, and I'm sharing my screen. Okay. It goes Shuklam Bharadaram Vishnum Shashivarnam Chaturbhujam Prasannavadanam Dhyayet Sarva Vighnopashantaye. It's beautiful. It's beautiful. It means one should meditate on Mahavishnu, dressed in white robes, moon-colored, four-armed, with a cheerful face for the removal of all obstacles. Wow. So anytime you want to begin something, start with thinking about Mahavishnu, because he's the remover of obstacles. And from him comes the power to Lord Ganapati or Ganesha that we otherwise pray to. So even Lord Ganesha seeks blessings from Mahavishnu. That's all from me. First class. That's right, because Lord Ganesh is a very powerful
devotee of the Lord, and he's given these powers by the Lord himself. So when the Lord is blessing, the devotee is ready in line to get the blessing. Very good point, Radhika. Thank you. Thank you. Hare Krishna. Happy Ekadasi. Happy Ekadasi. Thank you, Leena, for wonderful darshan. And Hare Krishna. Thank you, Radhika. Hey, everyone. thank you, Hare Krishna. Ekadasi ki jai. Bye.